भ्रष्टाचारस्य निर्मूलनम्। भूपालराज्ये कदाचित् अनीतिः अधिका अभवत्। सर्वे अपि उद्योगिनः भ्रष्टाः सञ्जाताः। उत्कोचेन विना कार्यमेव न सिद्ध्यति स्म तस्मिन् देशे। चारैः एतं विचारं ज्ञात्वा राजा मन्त्रिणम् आहूय, एतस्य विषयस्य श्रवणात् मम मनः प्रक्षुब्धम् अस्ति। भवान् यत्किमपि करोतु नाम, एषः भ्रष्टाचारराक्षसः अस्माकं देशात् बहिष्करणीयः एव। एतदर्थं भवते 15 दिनानां समयं ददामि इति आज्ञप्तवान्। राजा दत्तं कार्यं तस्य अवधिं च श्रुत्वा मन्त्री सम्भ्रान्तः अभवत्। सः अनुक्षणं नगरस्य सर्वेषाम् उद्योगिनां सभाम् आयोजितवान्। तत्र सः भूपालदेशे अपि भ्रष्टाचारः विराजते यत् तत्तु लज्जास्पदम्। अनीतिवतां सर्वेषां भ्रष्टाचारिणां दण्डनं करणीयम्। भ्रष्टाचारः विनाशनीयः एव इति उक्त्वा सर्वैः प्रतिज्ञां कारितवान्। कृतां प्रतिज्ञां स्मरन्तः अपि सर्वे उद्योगिनः अनन्तरदिनतः यथा पूर्वम् उत्कोचं स्वीकुर्वन्तः एव आसन्। रक्तस्य रुचिं ज्ञातवान् व्याघ्रः इव उद्योगिनः स्वदुरभ्यासं परित्यक्तुं न शक्ताः। विश्वासार्हाणां स्वगृहस्य आत्मीयानां कर्मकराणां द्वारा प्रवर्तमानं सर्वान् विचारान् ज्ञात्वा नितरां खिन्नः मन्त्री गृहम् आगत्य शिरसः उपरि हस्तं संस्थाप्य उपविष्टवान्। मनसः विक्षोभस्य कारणं पृष्टवती तस्य पत्नी। मन्त्री तां राज्यस्य अनीतेः विषयं सर्वं विवृत्य राज्ञा दत्तः अवधिः दिनद्वये समाप्यते। किन्तु भ्रष्टाचारः तु यथा पूर्वम् एव अनुवर्तते। उद्योगिनः सर्वे सम्भूय भ्रष्टाचारराक्षसस्य संहारार्थं प्रतिज्ञां कृतवन्तः। किन्तु सा वागाडम्बरमात्रप्रतिज्ञा जाता अस्ति। किं करणीयमिति न ज्ञायते इति उक्तवान्। तस्य पत्नी किञ्चित् कालं चिन्तयन्ती मौनं स्थितवती। पश्चात् मृदु हसन्ती, "अहो, एतदर्थं भवतः किमर्थं तावान् सम्भ्रमः? भवतः एतस्य जटिलायाः समस्यायाः इदमस्ति उत्तरम्" इति उक्त्वा किं करणीयम् इति पतिं रहसि कर्णे उक्तवती। मन्त्री पत्न्या सूचितस्य परिहारस्य विषये दीर्घं चिन्तनं कृत्वा निश्चितवान् यत् एतद्विषये इतोपि सरलः मार्गः अन्यः कोऽपि नास्ति इति। अवधेः समाप्तेः अनन्तरदिने एव राजा मन्त्रिणम् अभिनन्द्य, 15 दिनाभ्यन्तरे भवान् राज्यात् भ्रष्टाचारस्य निर्मूलनं कृतवान् अस्ति। एतादृशं कार्यं भवादृशः महामन्त्री एव कर्तुं प्रभवति। अतः श्वः सभायां देशरत्नम् इति बिरुदं दत्त्वा भवन्तं सम्मानयिष्यामि इति उक्तवान्। मन्त्री महता सन्तोषेण गृहम् आगत्य पत्न्यैः कृतज्ञताः समर्पितवान्। उक्तवान् च, युक्ते समये सञ्जीवनीसदृशम् उपायं भवती सूचितवती। भवत्याः सूचनानुसारम् अहं राज्ञः वार्ताहरेभ्यः गुप्तचरेभ्यः प्रभूतम् उत्कोचं दत्त्वा ते यथा राजानम् अनृतवार्तां प्रापयेयुः तथा कृतवान्। तच्छ्रुत्वा राजा चिन्तितवान् यत् तस्य उद्योगिनः सर्वे अत्यल्पे एव काले नीतिमन्तः अभवन् इति। गुप्तचरेभ्यः दत्तम् उत्कोचस्य धनम् अहं मदधीनेभ्यः सेवकेभ्यः च सङ्गृहीतवान्। ते तदधीनेभ्यः धनं प्राप्स्यन्ति। एवं सर्वं सुष्ठु अभवत् इति। वस्तुतः अस्माकं देशे भ्रष्टाचारः किमर्थम् एतावान् प्रबलः जातः अस्ति इति भवान् कदापि चिन्तितवान् वा? इति पृष्टवती मन्त्रिणः पत्नी।
तदा मन्त्री भवती एव कथयतु इति तां सूचितवान्। तदा सा उक्तवती भ्रष्टाचारराक्षसस्य अनेकानि मुखानि सन्ति। राजनीतिम् अजानता राज्यपरिपालनसामर्थ्येन कृतं सिंहासनारोहणमपि अनीतिद्योतकम् एव। अतः एव राज्ये सर्वत्र भ्रष्टाचारराक्षसः स्वेच्छया व्यवहरन् अस्ति इति। मन्त्री पत्न्याः वचनस्य यथार्थताम् अवगच्छन् मौनम् आश्रितवान्। कथा समाप्ता।